ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहमस्मि राजकुमारमिश्रः। अहं साम्प्रतं राष्ट्रियसंस्कृतसंस्थानेन सञ्चालिते हरियाणासंस्कृतविद्यापीठे हरियाणास्थे सहायकाचार्यपदे कार्यरतोऽस्मि साहित्यविभागे। भवन्तः काव्यप्रकाशस्य चतुर्थ उल्लासं तत्र रससन्दर्भम् अधीयानाः वर्तन्ते साम्प्रतं। भवन्तः यथा पूर्ववर्तिनि पाठे पठितवन्तः यत् लक्षणामूलध्वनिः यः वर्तते सः द्विविधः वर्तते। अभिधामूलध्वनिः इत्युक्ते अविवक्षितवाच्यध्वनिः यः वर्तते सः द्विविधः भवति। ममटः तावत् द्वौविध्येन अविवक्षितवाच्यध्वनिं प्रपञ्चयति। अर्थान्तसंक्रमितवाच्यध्वनिः अत्यन्ततिरस्कृतवाच्यध्वनिः। एतयोः द्वयोः भेदयोः उदाहरणमपि भवन्तः सर्वे पठितवन्तः। तदनन्तरं अभिधामूलध्वनिः यः वर्तते सोऽपि द्विविधः वर्तते लक्षणामूलध्वनिवत्। तत्र असंलक्ष्यक्रमव्यङ्ग्यध्वनिः संलक्ष्यक्रमव्यङ्ग्यध्वनिश्च। एतयोः यः प्रथमः वर्तते असंलक्ष्यक्रमव्यङ्ग्यध्वनिः तस्य अध्ययनं भवन्तः साम्प्रतं कुर्वाणः वर्तन्ते। असंलक्ष्यक्रमव्यङ्ग्यध्वनेः बहवः भेदाः वर्तन्ते। रसभाव तदाभास भावशान्त्यादिरक्रमः भिन्नो रसाद्यलङ्कारादलङ्कार्यतया स्थितः। अर्थात् असंलक्ष्यक्रमव्यङ्ग्यध्वनेः अनेके भेदाः वर्तन्ते। तत्र रसः, भावः, रसाभासः, भावाभासः, भावशान्तिः, भावसन्धिः, भावसबलता इत्यादयः भेदाः वर्तन्ते अस्य असंलक्ष्यक्रमव्यङ्ग्यध्वनेः। एतेषु भेदेषु प्रथमः स्थितः यः रसध्वनिः वर्तते तस्य रसध्वनेः स्वरूपं भवन्तः साम्प्रतं पठन्तः वर्तन्ते। मम्मटः तावत् रसान् कथं निरूपितवान् इति भवन्तः पठितवन्तः। तदनन्तरं रसपठनानन्तरं भवन्तः भावान् अपि ज्ञातवन्तः। यतोहि भावस्य नामग्रहणं तावत् द्वितीयस्थाने वर्तते रसभाव तदाभास इत्यस्यां कारिकायां। रसानां वर्णनं भवन्तः पठितवन्तः। तदनन्तरं भावानामपि वर्णनं भवन्तः पठितवन्तः यत् भावस्य उपस्थितिः काव्ये कथं भवति। तदनन्तरं तृतीयक्रमे वर्तते रसाभासः। रसभाव तदाभास। तदाभास इत्युक्ते रसभावयोः आभासः यत्र भवति अर्थात् रसाभासः भावाभासः। एतयोः रसाभास भावाभासयोः वर्णनं प्रस्तुतपाठेन भवन्तः ज्ञास्यन्ति च। तदनन्तरं भवन्तः भावसन्धिं भावसबलताम् इत्यादिकं भेदमपि भवन्तः ज्ञास्यन्ति प्रस्तुतपाठेन अनेन। रसाभासाः शृङ्गारादीनां रसानाम् अनुचितरूपेण वर्णनात् रसाभासाः भवन्ति। तदनौचित्यमपि अनेकप्रकारकं भवितुमर्हति। एतस्य अनौचित्यस्य निर्णयः सहृदयजनानां व्यवस्थानुसारं भवितुमर्हति। यथा रतिविषये अनौचित्यस्य अनेकं रूपं सम्भवति। एकस्याः स्त्रियः एकेन पुरुषेण सह प्रेम औचित्यपूर्णं भवति, किन्तु यदा एकस्याः स्त्रियः अनेकैः पुरुषैः सह प्रेमवर्णनं जायते तदा अनौचित्यं भवति। अतस्तत्र रसो न भवति नियमतः, प्रत्युत रसाभासो भवति। कथितमपि ग्रन्थान्तरे उपनायकसंस्थायां मुनिगुरुपत्नीगतायां च बहुनायकविषयायां रतौ तथानुभयनिष्ठायाम् आभासत्वं कथितं तथैव तिर्यगादिविषयायाम्। अर्थात् नायक स्थाने उपनायके रतिप्रदर्शनम् अनौचित्यं तथा च मुनिपत्न्यां गुरुपत्न्यां च रतिप्रदर्शनम् अनौचित्यं। तदनु एकस्याः नायिकायाः बहुषु नायकेषु रतिभावः अनौचित्यम् इत्थं वर्णनेन रसाभासो जायते। रसाभासोदाहरणम् इत्थं रसाभासस्वरूपं भवन्तो विस्तरेण ज्ञातवन्तः। इदानीं मम्मटधिया उदाहरणं प्रस्तूयते येन भवन्तः विषयम् अमुं ज्ञातुं सक्षमाः भवेयुः। यथा स्तुमः वामाक्षी क्षणमपि विनायं न रमसे विलेभे कः प्राणान् रणमखमुखेयं मृगयसे सुलग्ने को जातः शशिमुखीयमालिङ्गशिवलात्
तपः श्रीः कस्यैषा मदननगरी ध्यायसि तु यम्। अयि सुन्दरनयने यं विना त्वं क्षणमपि स्थातुं न प्रभवसि तादृक् भाग्यशाली कः, यस्य भाग्याय वयं प्रशंसां कुर्मः। कः युद्धरूपयज्ञे स्वप्राणाहुतिं दत्तवान् यं मृगयसे, यं त्वम् अनिवेशयसि। कः शुभलग्ने जातः यं त्वं समालिङ्गसि बलात्। हे मदननगरी, कस्य तपःश्री एतादृशी यं त्वं ध्यायसि। प्रस्तुत पद्यस्मिन् अनेक कामुक विषयम् अभिलाषं व्यनक्ति स्तुमः इति क्रियापदम्। अतोऽत्र अनेक कामुक विषयकाभिलाषत्वात् न रसः प्रत्युत रसाभास एव। अयं रसाभासः पशुपक्षिणां रसरतिभाव प्रदर्शनात् अपि भवतीति भवद्भिः पठितम् एव। मम्मटः स्वग्रन्थे रसाभासस्य एकमेव उदाहरणं प्रस्तौति यस्मिन् अनेक कामुक विषयः अभिलाषो विद्यते, किन्तु अन्यस्य रसाभावभेदस्य उदाहरणं स न प्रस्तौति। अतः भवतां रसाभास संदर्भे ज्ञानं सम्यक्तया जागृतं भवेदिति धिया ग्रन्थात् तरादपि उदाहरणं प्रस्तूयते। आचार्य विश्वनाथः स्वग्रन्थे रसाभासस्य उदाहरणमिदं प्रदर्शयति यथा मधुद्विरेफः कुसुमैकपात्रे पपौ प्रियां स्वामनुवर्तमानः शृङ्गेण च स्पर्शनिमीलिताक्षिं मृगीमकण्डूयत कृष्णसारः। द्विरेफः भ्रमरः प्रियाम् अनुवर्तमानः अनुराग प्रदर्शनाय अनुकूलयन् कुसुमैकपात्रे मधु पपौ शृङ्गेण च स्पर्शसुखेन निमीलिताक्षिं स्वां मृगीं कृष्णसारः गाढम् अकण्डूयत। अत्र भ्रमरस्य रतेः वर्णनं वर्तते, तथा च मृगस्य च रतिवर्तनं वर्तते। अत्र मानवस्य रतिवर्णनं नास्ति, अतोऽत्र रसाभासः। भावाभासाः भावस्य अनौचित्यात् भावाभासो जायते, यथा प्राकासुधाकरमुखी तरलायताक्षी सास्मेरयौवनतरङ्गितविभ्रमाङ्गी तत्किं करोमि विदधे कथमत्र मैत्रीं तत्स्वीकृति व्यतिकरे क इवाभ्युपायः। सीताम् उद्दिश्य रावणस्य उक्तिरियम्। राकायाम् अखण्डचन्द्रिकायां पूर्णिमायां यः सुधाकरश्चन्द्रः तद्वन्मुखं यस्याः तथाविधा तरले चञ्चले आयते दीर्घे अक्षीणी यस्याः तादृशी स्मेरम् ईषत्प्रकाशं यौवनं तेन तरङ्गिताः तरङ्गवत् उत्तरोत्तराम्भशीलाः विभ्रमाः येषु तथाविधानि अङ्गानि यस्याः तथाभूता एतादृशी सा सीता अस्ति। तस्मात् अनुपेक्षणीय गुणत्वात् किं करोमि तत्प्राप्तये तया सह मैत्रीं मित्रतां कथं केनोपायेन विदधे करोमि। मैत्रीकरणे न कश्चित् उपायः। एवं सति तया मम स्वीकृतिः तत्सम्बन्धे अभ्युपायः क इव। अत्र इव शब्दः संभावनायां कः संभाव्यते न कोऽपि इत्यर्थः। अत्र अनौचित्यं दर्शयामः। आदौ वाच्यः स्त्रियो रागः पश्चात् पुंसस्तदङ्गितैः इत्येवं विधवर्णनम् औचित्यपूर्णं, किन्तु अत्र रावणस्य अनुरागस्य वर्णनं प्रथमतया कृतं, तथा च अननुरक्तायाम् अनुरागो अयुक्तः इति धियापि चात्र अनौचित्यम्। अत्र सीतां प्रति रावणस्य चिन्ता इत्याख्यो व्यभिचारी भावः दर्शितो वर्तते, अतोऽत्र दोषः, तस्मात् अत्र भावाभासः। साहित्यदर्पणकारो भावाभासस्य सुन्दरम् उदाहरणं प्रस्तौति स्वग्रन्थे, तदपि भवन्तः पठन्तु, येन भवतां विषयेऽस्मिन् प्रावीण्यम् इतोपि अधिकं स्यात्। यस्यालीयत सल्कसीं निजलधिः पृष्ठे जगन्मण्डलं द्रष्टायां धरणी नखेदिति सुता धीसः पदे रोदसी क्रोधे क्षत्रगणः सरे दशमुखः
पाणौ प्रलम्बासुरो ध्याने विश्वमसावधार्मिककुलं कस्मैचिदस्मै नमः। यस्य मत्स्यावतार रूपदेवस्य सल्कसिम्नि सम्पूर्णः जलधि सागरः अलीयत तस्मै कस्मैचित् देवाय नमः। यस्य कूर्मावतार रूपदेवस्य पृष्ठे जगन्मण्डलं समाविष्टं तस्मै कस्मैचित् देवाय नमः। यस्य वाराह रूपदेवस्य दृष्टायां समग्रा धरणी तस्मै कस्मैचित् देवाय नमः। यस्य नृसिंहरूपदेवस्य नखे हिरण्यकशिपुः समाविष्टः तस्मै कस्मैचित् देवाय नमः। यस्य वामनरूपदेवस्य पदे पादतले पृथिवी अंतरिक्षं च समाविष्टं तस्मै कस्मैचित् देवाय नमः। यस्य परशुरूपदेवस्य क्रोधे समग्र क्षत्रियगणः विनष्टः तस्मै कस्मैचित् देवाय नमः। यस्य रामरूपदेवस्य सरे रावणः विनष्टः तस्मै कस्मैचित् देवाय नमः। यस्य कृष्णरूपदेवस्य पाणौ प्रलम्बासुरः विनष्टः तस्मै कस्मैचित् देवाय नमः। यस्य बुद्धरूपदेवस्य ध्याने विश्वम् आगतं तस्मै कस्मैचित् देवाय नमः। यस्य कल्किरूपदेवस्य अधार्मिककुलं समाविष्टं तस्मै कस्मैचित् देवाय नमः। अत्र भगवतः विष्णोः दशावतारस्य वर्णनं वर्तते। तादृशाय दशावतारसम्पन्नाय कस्मैचित् देवाय नमः इति कथनात् भगवद्विषयिणी रतिः प्रदर्शिता वर्तते, तस्मादत्र भावाभासः। अत्र पर्यन्तं काव्यप्रकाशकारो मम्मटः रसरसाभास भावभावाभासानां वर्णनं क्रमिकतया कृतवान्। इदानीं भावशान्तिः, भावोदयः, भावसन्धिः, भावसबलता च अवसरप्राततया निरूप्यन्ते। भावस्य शान्तिरुदयः, सन्धिः सबलता तथा। अत्र कारिकास्थ भावपदं सर्वत्र अन्वेति। शान्तिर्नाम प्रशमः, उदयो नाम उत्पत्तिः, सन्धिः एककालमेव तुल्यकक्षयोः आस्वादः, समकालमेव विरुद्धयोरपि तुल्यरूपयोः आस्वादो वा। सबलता च पूर्वोपमर्देन परपरोदयः। अर्थात् यत्र श्लोके व्यभिचारी भावः व्यज्यते किन्तु तस्य शान्तिः जायते तत्र भावसन्धिः भवति। यत्र श्लोके कोऽपि व्यभिचारी भावः उदयमयते तत्र भावोदयः भवति। यत्र च श्लोके समानुकोटिकौ द्वौ भावौ व्यज्येते समानकालमेव तत्र भावसन्धिः भवति। यत्र च श्लोके एकेन सह अनेके भावाः व्यज्यन्ते तत्र भावसबलता भवति। इदानीं क्रमप्राप्तं भावशान्तिः उपस्थाप्यते। इदानीं क्रमप्राप्तं भावशान्तिसंज्ञकं रसभेदम् उपस्थापयामः। यथा तस्याः सान्द्रबिलेपनस्तनतटप्रश्लेषमुद्राङ्कितं किं वक्षश्चरणानतिव्यतिकरव्याजेन गोपायते इत्युक्ते क्व तदित्युदीर्य सहसा तत्सम्प्रमाष्टुं मया साश्लिष्टा रभसेन तत्सुखवशात् तन्व्या न तत् विस्मृतम्। अमरुक शतके खण्डितायाः स्वनायिकायाः कोपतः शान्तिवृत्तान्तं वयस्यं प्रति कथयतो धृष्टनायकस्य उक्तिरियम्। तस्याः सपत्न्याः सान्द्रं निबिडं श्रीखण्डादिविलेपनं यत्र तथाभूतस्य स्तनतटस्य प्रकृष्टो यः श्लेषः परिरम्भः तेन यां मुद्रा स्तनाकारं विलेपनमयं चिह्नं तेनाङ्कितं तदीयत्वेन ज्ञापितम् इत्यर्थः। अतः तस्याः सपत्न्याः तादृशं चिह्नं मम चरणयोः प्रणामव्याजेन कथं गोपायते इति यावदेव मे पत्नी इत्थं पृष्टवती तावदेव मया सा रभसेन त्वरया गाढम् आलिङ्गता। तदा लिङ्गनजन्यानन्दप्रवाहमगना तत्पूर्वं दृष्टं सपत्न्या मुद्राङ्कितत्वं विस्मृतवती। अत्र नायिकायाः कोपरूपभावस्य पूर्वं कारणम् उपस्थापितं वर्तते। तथा च रचनाचातुर्येण तस्य कोपभावस्य शान्तिरपि दर्शिता वर्तते। अतोऽत्र भावशान्तिः भावोदयस्य इदानीं भवतां समक्षम् उदाहरणं प्रस्तूयते। भावोदयः यत्र कस्यचित् भावस्य उदयः जायते तत्र भावोदयो भवति। यथा एकस्मिन् शयने विपक्षरमणी नामग्रहे मुग्धया सद्यो मानपरिग्रहग्लपितया चाटूनिकुर्वन्नपि आवेगादवधीरितः प्रियतमस्तु श्रीं स्थितस्तक्षणं मा भूत् सुप्त इवेत्यमन्दवलितग्रीवं पुनर्वीक्षितः। एकस्मिन्
शयने स्वनायिकया सह स्थितो नायकः स्वनायिका नामग्रह प्रसंगे यावदेव भ्रमात् अपरनायिकायाः नामग्रहं कृतवान् तावदेव सा नायिका कुपितवती। सा नायकेन चाटुतया अनुनीयमानापि आवेगात् नायकं तिरस्कृतवती। नायिकायाः तेन तिरस्कारेण सः नायकः तस्मिन्नेव क्षणे तूष्णीं मौनरूपेण स्थितः। पश्चात् नायकोऽयं सुप्तः किम् इति धिया स्वमनोरथसिद्धये तया अमन्देन स्वग्रीवां बलैकृत्य नायकः भूयो भूयो वीक्षितः। अत्र सुरतविषयस्य औत्सुक्यस्यापि चमत्कारः तथा च कोपशान्तिः अपि वर्तते। कोपस्य शान्तिः दर्शित्वात् भावशान्तिः इत्यस्य आशंका न अत्र कार्या, यतो हि सुरतविषयस्य औत्सुक्यस्य उदयः एव चमत्करोति सहृदय हृदयं न च कोपशान्तिः, तस्मादत्र भावोदयः। इदानीं भावसन्धिः उपस्थाप्यते भवतां समेषां पुरस्तात्। भावसन्धिः उत्सिक्तस्य तपः पराक्रमनिधेरभ्यागमादेगतः सत्संगप्रियता च वीररवसोत्फालश्च मां कर्षतः वैदेही परिरम्भ एष च मुहुश्चैतन्यमामीलयन् आनंदी हरिचंदनेन्दु शिशिरस्निग्धो रुणत्यन्यतः। महावीर नाटके द्वितीये अंके सीताम् आलिंगतः श्रीरामस्य परशुरामागमने उक्तिरियम्। उत्सिक्तस्य ख्यातस्य अहंकृतस्य च तपः पराक्रमयोः निधेः स्थानभूतस्य ईदृशस्य परशुरामस्य अभ्यागमात् आगमनेन एकतः एकस्यां दिशि सतः समीचीनस्य परशुरामस्य संगे या प्रियता तच्च वीरस्य रभस उत्साह तस्य उत्फालः उद्रेकः वीरोचितोत्साहोद्रेकः च एतौ द्वौ अपि मां कर्षतः आकर्षतः। अत्र चकारद्वयं द्वयोः प्राधान्यसूचनाय। अपरश्च वैदेह्याः सीतायाः परिरम्भः आलिङ्गनं। कीदृशः परिरम्भः? हरिचन्दनेन्दुशिशिरः आनन्दी मे चैतन्यं परशुराम निकटगमनात् रुणद्धि। अत्र मुनौ अत्यादरणीयत्वज्ञानजन्यत्वराविशेषः पूर्वार्धेन वाक्येन गम्यते, हर्षस्तु उत्तरार्धवाक्येन गम्यते। अनयोः तुल्यकालमेव आस्वादः इति तयोर्मेलनरूपसन्धिः। अत्र परिरम्भकृतहर्षः मुनि आगमनात् मिलनत्वरात्वं चेति द्वौ अपि भावौ समानुकोटिकौ स्तः, अतोऽत्र भावसन्धिः। भावसबलता भवतां समक्षं प्रस्तूयते। क्वाकार्यं ससलक्ष्मणः क्व च कुलं भूयोऽपि दृश्येत सा दोषाणां प्रशमाय नः श्रुतमहो कोपेऽपि कान्तं मुखं किं वक्षत्यपकल्मषाः कृतधियः स्वप्नेऽपि सा दुर्लभा चेतः स्वास्थ्यमुपैहि कः खलु युवा धन्योधरं धास्यति। क्व अकार्यमिदं कर्तुम् अयोग्यम् अकार्यं तथा च क्व शशलक्ष्मणः शशः मृगभेदः लक्ष्मचिह्नं यस्य तस्य कुलम्। अत्र क्व द्वयेन ज्ञानद्वयस्य अनवस्थिति प्रतिपत्तिः, तेन अत्यंत अनौचित्यं व्यज्यते। अर्थात् क्व इदम् अनुचितं कार्यं क्व च चन्द्रस्य कुलम्। अत्र तर्को नाम व्यभिचारी व्यज्यते। किं सा कदाचित् द्रष्टुं नैव मिलिष्यति? औत्सुक्यं व्यज्यते। मया दोषाणां शमनाय शास्त्रम् अधीतम् इत्यनेन मतिः व्यज्यते। क्रोधेऽपि तस्याः मुखं रुचिरं भाति स्म इत्यनेन स्मरणं व्यज्यते। एवं व्यवहारेण माम् अपकल्मषाः विद्वांसः किं कथयिष्यन्ति इत्यनेन शङ्का व्यज्यते। सा तु स्वप्नेऽपि दुर्लभा इत्यनेन दैन्यं व्यज्यते। रे चेतः धैर्यं स्थापय इत्यनेन धृतिः व्यज्यते। न जाने कः भाग्यवान् तस्याः अधरामृतं पास्यति इत्यनेन चिन्ता व्यज्यते। अत्र वितर्क औत्सुक्य मति स्मरण शंका दैन्य धृति चिंता नामकानां व्यभिचारिणां समकालिक योगात् भावशबलता वर्तते। इत्थं रस रसाभास भाव भावाभास भाव शांति भावोदय भाव संधि भाव शबलानां निरूपणं विधाय इदानीं रसवदलंकाराः निरूप्यन्ते। संदर्भेऽस्मिन् ममटो वक्ति मुख्ये रसेऽपि तेङ्गित्वं प्राप्नुवन्ति कदाचन। अर्थात् मुख्ये रसे विद्यमाने सति कुत्रचित् भावशान्त्यादिरपि अंगित्वं प्रधानतां वा प्राप्नोति।
तद्दशायाम् अयं भावशान्त्यादिभेदः अलङ्कारतां प्राप्नोति न च रसताम्। अयं भावशान्त्यादिभेदः मुख्ये रसे विद्यमानेपि राजानुगत विवाह प्रवृत्त भृत्यवत् अंगित्वं प्राप्नोति। अर्थात् लोके यथा कोऽपि राजा स्वस्य कस्यचित् कृपापात्रस्य भृत्यस्य विवाहे सम्मिलितो भवति, तस्मिन् समये नृपापेक्षया वररूपस्य भृत्यस्य प्रधानता भवति। तथैव यत्र विभावानुभाव विचारे संयोगात् स्थायी भावस्य उद्रेकेण रसस्य आस्वादनं भवति, तत्र रसः रसाति ध्वनिः वा तदशायां च रसस्य प्राधान्यं भवति। अपि च यत्र अनुभावद्वारा व्यक्तस्य व्यभिचारी भावोद्रेकेण रसस्य आस्वादो जायते, तत्र भावध्वनिः। इत्थमेव यत्र वस्तुनः अलङ्कारस्य वा प्राधान्यं, तत्र वस्तुध्वनि उत अलङ्कारध्वनिः जायते। राजानुगतभृत्यस्य यद् उदाहरणं दत्तं तस्याभिप्रायः अयमेव यत् आपाततः भृत्यस्य प्रधानतायाः प्रतीतौ अपि पारमार्थिकी प्रधानता राज्ञ एव, तथैव रससम्पर्केण आपाततः भावशान्त्यादिभेदस्य प्रधानतायामपि अन्तिमा प्रधानता रसस्यैव। इत्थम् असंलक्ष्यक्रमव्यङ्ग्यस्य विषयः समाप्तः। संलक्ष्यक्रमव्यङ्ग्यध्वनिः मम्मटाचार्येण अस्मिन् चतुर्थे उल्लासे ध्वनेः निरूपणं प्रारब्धम्। सर्वप्रथमं मम्मटेन ध्वनिः द्विविधतया प्रपञ्चितः। अविवक्षितवाच्यध्वनिः लक्षणामूलध्वनिः, अपरश्च विवक्षितान्यपरवाच्यध्वनिः अर्थात् अभिधामूलध्वनिः। एतयोः अविवक्षितवाच्यध्वनिः अर्थात् लक्षणामूलध्वनिः अर्थान्तरसंक्रमितभेदेन अत्यन्ततिरस्कृतवाच्यभेदेन च द्विविधः। विवक्षितान्यपरवाच्यस्य अर्थात् अभिधामूलध्वनेः असंलक्ष्यक्रमव्यङ्ग्यः संलक्ष्यक्रमव्यङ्ग्यश्चेति द्वौ भेदौ कृतौ। एतयोः द्वयोः भेदयोः असंलक्ष्यक्रमध्वनिः रसादिध्वनिः। अत्र रसादिकथनेन रसाः भावाः रसाभासाः भावाभासाः भावशान्तिः भावोदयः भावसन्धिः भावसबलता च गृह्यन्ते। अतः एतेषां वर्णनं जातम्। इदानीं संलक्ष्यक्रमध्वनिः अर्थात् अभिधामूलध्वनिः क्रमप्राप्तो वर्णनाय वर्तते। अतः तदेव विवेच्यते। अनुस्वानाभसंलक्ष्य क्रमव्यङ्ग्यस्थितिस्तु यः शब्दार्थोभयशक्त्युत्थस्त्रिधा स कथितो ध्वनिः। घण्टायां वाद्यमानायां प्रधान शब्द प्रतीतेः अनन्तरं यथा छोदीया नपरोनुरणन अनुस्वान प्रतिध्वनि पदाभिधेयः शब्दविशेषः प्रतीयते, तदाभ तत्सदृशः संलक्ष्यो गेयः क्रमः पौर्वापर्यम् अर्थात् व्यञ्जकेन सह यस्यैवं भूतस्य व्यङ्ग्यस्य स्थितिर्यस्मिन् ध्वनौ काव्यभेदे सह इत्यर्थः। यथा ध्वनिप्रतिध्वन्योः क्रमो लक्ष्यते, यथा वस्तु अलङ्कृति तद्व्यञ्जकयोः यत्रेति भावः, एवं भूतो यः ध्वनिः सः शब्दः अर्थश्चोभयं च तेषां या शक्तयः व्यञ्जनाः तत् उत्तिष्ठन्ति प्रादुर्भवन्ति, यः सः तदुद्भवति इति त्रिधा त्रिप्रकारः कथितः। अर्थात् संलक्ष्यक्रमव्यङ्ग्यध्वनि त्रिधा शब्दशक्त्युक्तभेदेन अर्थशक्त्युक्तभेदेन उभयशक्त्युक्तभेदेन च। किं वा शब्दशक्ति मूलानुरणन रूप व्यङ्ग्यः अर्थशक्ति मूलानुरणन रूप व्यङ्ग्यः उभयशक्त्युत्थ मूलानुरणन रूप व्यङ्ग्यश्चेति त्रिविधः शब्दशक्त्युत्थ ध्वनिभेदाः। इत्थं संलक्ष्यक्रमव्यङ्ग्यस्य प्रकारत्रयमाख्याय तत्र प्रथमं भेदं विभजते मम्मटाचार्यः। अलङ्कारोऽथ वस्त्वेव शब्दाद् यत्रावभासते प्रधानत्वेन सज्ञेयः शब्दशक्त्युद्भवो द्विधा। अर्थात् यत्र शब्दात् अलङ्कारः वस्तु वा प्राधान्येन अवभासते सः ध्वनिः शब्दशक्त्युद्भवः कथ्यते। भेदेऽस्मिन् यः वस्तुध्वनिः तथा च यः अलङ्कारध्वनिः आगच्छति तस्य हेतु शब्द एव वर्तते। यदि शब्दे परिवर्तनं विधाय तत्पर्यायः प्रयुज्यते तर्हि तादृशध्वनिः निष्पत्तिरेव भवितुम् नार्हति। अतः शब्द परिवृत् असहत्वं भवति तस्मिन् शब्दे। शब्दशक्ति मूलालङ्कार ध्वनेरुदाहरणम् उल्लास्य कालकरवाल महाम्बुवाहं देवेन येन जरठोर्जितगर्जितेन निर्वापितः शकल एव रणे रिपूणां धारा जलैस्त्रिजगति ज्वलितः प्रतापः। अत्र वाच्यपक्षे प्राकरणिक राजपक्षे येन प्रकृतेन देवेन राज्ञा जरठं कठोरम् ऊर्जितं बलवत् गर्जितं सिंहनादो यस्य तथाविधेन कालो वैरिसंहर्ता यः करवालः खड्गः तत्र यन्महत्
अतिशयितम् अम्बुदारा जलं तस्य वाह प्रवाह प्रसरणं तम उल्लास्य तीक्ष्णीकरणेन अधिकं कृत्वा धाराजलैः खड्गधारा कान्तिभिः रिपूणां शत्रूणां त्रिजगति त्रिभुवने ज्वलितः अतिप्रसिद्धिं प्राप्तः सकल एव प्रतापः शौर्यख्यातिरूपः रणे संग्रामे निर्वापितः विलेपितः इत्यर्थः। अत्र व्यङ्ग्यपक्षे किं वा अपराकरणिक इंद्रपक्षे तु येन देवेन मेघाधिपतिना इंद्रेण जर्ठं गंभीरम् ऊर्जितं यद्गर्जितं गर्जनं तेनोपलक्षितं महामुवाहं मेघम् उल्लास्य प्रकाश्य रणे तेजो विषयक जलकोलाहले सति यद्वा अंगारादिषु जले पात्यमाने जायमानः शब्दो रणः तस्मिन् सति धारा कृतिभिः जलैः त्रिभुवने रिपूणाम् अर्थात् जलशत्रूणां तेजसां सकलः प्रकृष्टः तापः औष्ण्यं निर्वापितः शमितः इत्यर्थः। अत्र राजपक्ष इंद्रपक्षयोश्च वाक्यस्य असंबद्धता न स्यात्, अतः प्राकरणिके राजपक्षे अप्राकरणिके इंद्रपक्षे च उपमानुपमेय भावः कल्प्यते। अतोत्र उपमालंकारो व्यङ्ग्यः। शब्द शक्त्युत्थ विरोधाभासालंकार ध्वनिरुदाहरणम् तिग्म रुचिर प्रतापो विदुरनुसाकृत विभो मधुरलीलः मतिमान तत्ववृत्तिः प्रतिपद पक्षाग्रणिर्विभाति भवान्। हे विभो स्वामिन् भवान् विभाति शोभते कीदृशो भवान् इत्याकांक्षायाम् आह। खलेषु तिग्मः तीक्ष्णः सुजनेषु रुचिरो मनोहरः प्रतापः दण्डादिजनितं तेजो यस्य सः तथा विधुराणां शत्रूणां निषेव निशा मरणं तत्कर्ता तथा मधुरा मनोज्ञा लीला चेष्टा यस्य सः मतिः शास्त्रादि तात्पर्य निर्णायिका बुद्धि मानस चित्ति समुन्नति तयोः तत्वेन याथार्थेन सारेण वा वृत्तिर्वर्तनं यस्य सः प्रतिपदं प्रतिस्थानं पक्षाणाम् आत्मीयानाम् अग्रणीः अग्रेसरः एतादृशो भवान् विभातीति। इत्थम् एतादृशार्थ परिज्ञाने न कोऽपि विरोधः उत्पद्यते। यथा तिग्मः तीक्ष्णः रुचिः कान्ति यस्य सः सूर्य इत्यर्थः। अत्र च अप्रताप प्रतापरहित अनुसरणः इत्यर्थः। अत्र द्वयोः विरोधः उत्पद्यते। यत् सूर्य प्रतापरहित कथं भवितुमर्हति, किन्तु अयम् उत्पद्यमानो विरोधः शत्रून् प्रति तिग्म प्रहारवान् मित्राणि च प्रति मधुर प्रतापवान् राजा इत्यर्थ स्वीकारात् नश्यति। तथा च विधु चन्द्रः अथ च अनिशाकृत न रात्रिकृत वा इत्यस्य चन्द्रो नाम निशाकृत एवं विधः चन्द्रः कथम अनिशाकृत भवितुमर्हति इत्यत्र विरोधः। किन्तु विरोधोऽयं विधुराणां निशाकृत मरणकर्ता इत्यर्थ स्वीकारात् नश्यति। तथा च मधुरलीलः इत्यत्र मधु वसन्तः स च अलीलः लीलारहितः इत्यत्र विरोधः। वसन्ते लीलायाः सत्त्वात्, किन्तु विरोधोऽयं मधुरा लीला यस्य सः मधुरलीलः राजा इत्येवं विधार्थ स्वीकारात् नश्यति। तथा च मतिमान तत्ववृत्तिः इत्यत्र मतिमान अतत्ववृत्तिः इति द्वयोः विरोधः उत्पद्यते। किन्तु विरोधोऽयं मतिः प्रतिभा तया प्रतिभया मानेन च तत्त्वं वृणातीति मतिमान तत्ववृत्तिः इत्येवं विध अर्थ स्वीकारात् नश्यति। अयं च प्रतिपद पक्षाग्रणिः इत्यत्र प्रतिपद तिथि अपक्षाग्रणिः शुक्लपक्षस्य कृष्णपक्षस्य वा अग्रणिः नास्ति इत्यत्र विरोधः। किन्तु विरोधोऽयं प्रतिपदं नाम प्रतिस्थानं पक्षस्य स्वजनस्य अग्रणिः इत्यर्थ स्वीकारात् नश्यति। अतोत्र शब्दशक्त्या पदभंगेन विरोधाभास नामालंकारो व्यज्यते। शब्दशक्त्युत्थ विरोधाभासस्य द्वितीयम् उदाहरणम्। अमितः समितः प्राप्तैरुत्कर्षैः हर्षद प्रभो अहितः सहितः साधु यशोभिः रसतामसि। शत्रुमित्रयोः हर्षं द्यति खण्डयति ददाति चेति हे हर्षद। शत्रु हर्ष खण्डक मित्र हर्षदायक प्रभो स्वामिन् त्वं समितः संग्रामात् प्राप्तैः उत्कर्षैः अमितः अपरिच्छिन्नः असि। असतां खलानाम् अहितः दण्डविधायकत्वेन शत्रुः अतएव साधुभिः उत्कृष्टैः यशोभिः सहितः युक्तः असि वर्तसे। इदानीं प्रस्तुत पद्ये विरोधाभासः साध्यते। अमितः अत्र मितं नाम मानं, तस्माद् रहितः अथ च समितः मानसहितः अर्थात् यो मानरहितः अर्थात अमितः वर्तते सः समितः मानसहितः कथं भवितुमर्हति इति विरोधः। पूर्वस्मिन् उदाहरणे तिग्म रुचिर प्रतापो इत्यत्र विरोधाभास अलङ्कारः
पदानां भङ्गत्वे सिद्ध्यति, किन्तु अत्र अमितः समितः इत्युदाहरणे पदानां भङ्गेन विना विरोधः सिद्ध्यति इति विशेषता द्वयोः पद्ययोः विरोधाभाससिद्धौ। साम्प्रतं विषयसङ्ग्रहः क्रियते भवतां समेषां पुरस्तात्। विषयसङ्ग्रहः प्रस्तुत पाठमाध्यमेन भवन्तः अनेकान् शास्त्रीय विचारान् पठितवन्तः। तत्र सर्वप्रथमम् आचार्य मम्मटः ध्वनिकाव्यं विभजते। तत्र अविवक्षित वाच्य ध्वनिः यः वर्तते अर्थात् लक्षणामूल ध्वनिः यः वर्तते तस्य द्वौ भेदौ वर्तेते। अर्थान्तर संक्रमित वाच्य ध्वनिः अत्यंत तिरस्कृत वाच्य ध्वनिः, एतौ द्वौ भेदौ भवद्भिः सर्वैः पठितौ। तदनन्तरम् अभिधामूलां ध्वनिं मम्मटः विभजते। तत्र द्वौ भेदौ आस्ताम्। असंलक्ष्य क्रम व्यंग्य ध्वनि, संलक्ष्य क्रम व्यंग्य ध्वनिश्च। तत्र असंलक्ष्य क्रम व्यंग्य ध्वनिः वर्तते सः बहुविधः वर्तते। रस भाव तदाभास भाव शान्त्यादिर क्रमः भिन्नो रसाद्यलङ्कारात् अलङ्कार्यतया स्थितः इति रूपेण। इतः पूर्ववर्तिनि पाठे भवन्तः रसाः पठिता, भावाः अपि पठिता। तदनु तदाभासयोः वर्णनम् अवशिष्टमासीत्। तदाभासयोः इत्युक्ते रसस्य आभासः भावस्य च आभासः, तयोः रसाभासयोः उदाहरणं पठनीयमासीत्। एतयोः द्वयोः उदाहरणं भवन्तः प्रस्तुतेन पाठेन पठन्ति। तदनन्तरं भावशान्तिः, भावसन्धिः, भावसबलता इत्यादयः ये भेदाः वर्तन्ते तेषां भेदानामपि भवन्तः उदाहरणानि पठितवन्तः। नमस्कारः, धन्यवादश्च।